अथ 25,000 सर्गः। अयोध्याम् तु समालोक्य चिन्तयामास राघवः। प्रियकामः प्रियम् रामस्ततस्त्वरितविक्रमः। चिन्तयित्वा ततो दृष्टिम् वानरेषु न्यपातयत्। उवाच धीमांस्तेजस्वी हनूमन्तम् प्लवङ्गमम्। अयोध्याम् त्वरितो गत्वा शीघ्रम् प्लवगसत्तमा। जानीहि कच्चित् कुशली जनो नृपतिमन्दिरे। शृङ्गवेरपुरम् प्राप्य गुहम् गहनगोचरम्। निषादाधिपतिम् ब्रूहि कुशलम् वचनान् मम। श्रुत्वा तु माम् कुशलिनमरोगम् विगतज्वरम्। भविष्यति गुहः प्रीतः सममात्मसमः सखा। अयोध्यायाश्च ते मार्गम् प्रवृत्तिम् भरतस्य च। निवेदयिष्यति प्रीतो निषादाधिपतिर्गुहः। भरतस्तु त्वया वाच्यः कुशलम् वचनान् मम। सिद्धार्थम् शंसमान् तस्मै सभार्यम् सह लक्ष्मणम्। हरणम् चापि वैदेह्या रावणेन बलीयसा। सुग्रीवेण च संवादम् वालिनश्च वधम् रणे। मैथिल्यन्वेषणम् चैव यथा चाधिगता त्वया। लङ्घयित्वा महातोयमापगापतिमव्ययम्। उपयानम् समुद्रस्य सागरस्य च दर्शनम्। यथा चकारितः सेतू रावणश्च यथा हतः। वरदानम् महेन्द्रेण ब्रह्मणा वरुणेन च। महादेवप्रसादाच्च पित्रा मम समागमम्। उपयातम् च माम् सौम्य भरताय निवेदय। सह राक्षसराजेन हरीणामीश्वरेण च। जित्वा शत्रुगणान् रामः प्राप्य चानुत्तमम् यशः। उपायाति समृद्धार्थः सह मित्रैर्महाबलैः। एतच्छ्रुत्वा यमाकारम् भजते भरतस्ततः। स च ते वेदितव्यः स्यात् सर्वम् यच्चापि माम् प्रति। ज्ञेयाः सर्वे च वृत्तान्ता भरतस्येङ्गितानि च। तत्त्वेन मुखवर्णेन दृष्ट्या व्याभाषितेन च। सर्वकामसमृद्धम् हि हस्त्यश्वरथसङ्कुलम्। पितृपैतामहम् राज्यम् कस्य नावर्तयेन्मनः। सङ्गत्या भरतः श्रीमान् राज्येनार्थी स्वयम् भवेत्। प्रशास्तु वसुधाम् सर्वामखिलाम् रघुनन्दनः। तस्य बुद्धिम् च विज्ञाय व्यवसायम् च वानरा। यावन्न दूरम् याता स्मः क्षिप्रमागन्तुमर्हसि। इति प्रतिसमादिष्टो हनूमान् मारुतात्मजः। मानुषम् धारयन् रूपमयोध्याम् त्वरितो ययौ। अथोत्पपात वेगेन हनूमान् मारुतात्मजः। गरुत्मानिव वेगेन जिघृक्षन्नुरगोत्तमम्। लङ्घयित्वा पितृपथम् विहगेन्द्रालयम् शुभम्। गङ्गायमुनयोर्भीमम् समतीत्य समागमम्। शृङ्गवेरपुरम् प्राप्य गुहमासाद्य वीर्यवान्। स वाचा शुभया हृष्टो हनूमानिदमब्रवीत्। सखा तु तव काकुत्स्थो रामः सत्यपराक्रमः। स सीतः सह सौमित्रिः स त्वाम् कुशलमब्रवीत्। पञ्चमीमद्य रजनीमुषित्वा वचनान्मुनेः। भरद्वाजाभ्यनुज्ञातम् द्रक्ष्यस्यत्रैव राघवम्। एवमुक्त्वा महातेजाः सम्प्रहृष्टतनूरुहः। उत्पपात महावेगाद्वेगवानविचारयन्। सोपश्यद्रामतीर्थम् च नदीम् वालुकिनीम् तथा। मरूथीम् गोमतीम् चैव भीमम् शालवनम् तथा। प्रजाश्च बहुसाहस्री स्फीतान् जनपदानपि। स गत्वा दूरमध्वानम् त्वरितः कपिकुञ्जरः। आससादद्रुमान् फुल्लान् नन्दिग्रामसमीपगान्। सुराधिपस्योपवने यथा चैत्ररथे द्रुमान्। स्त्रीभिः सपुत्रैः पौत्रैश्च रममाणैः स्वलङ्कृतैः। क्रोशमात्रे त्वयोध्यायाश्चीरकृष्णाजिनाम्बरम्। ददर्श भरतम् दीनम् कृशमाश्रमवासिनम्। जटिलम् मलदिग्धाङ्गम् भ्रातृव्यसनकर्षितम्। फलमूलाशिनन्दान्तम् तापसम् धर्मचारिणम्। समुन्नतजटाभारम् वल्कलाजिनवाससम्। नियतम् भावितात्मानम् ब्रह्मर्षि समतेजसम्।
पादुके ते पुरस्कृत्य प्रशासन्तम् वसुन्धरा चातुर्वर्ण्यस्य लोकस्य त्रातारम् सर्वतो भयात् उपस्थितममात्यैश्च शुचिभिश्च पुरोहितैः बलमुख्यैश्च युक्तैश्च काषायाम्बरधारिभिः न हि ते राजपुत्रम् तम् चीरकृष्णाजिनाम्बरम् परिभोक्तुम् व्यवस्यन्ति पौरा वै धर्मवत्सलाः तम् धर्ममिव धर्मज्ञम् देहबन्धमिवापरम् उवाच प्राञ्जलिर्वाक्यम् हनूमान् मारुतात्मजः वसन्तम् दण्डकारण्ये यम् त्वम् चीरजटाधरम् अनुशोचसि काकुत्स्थम् सत्त्वाम् कौशलमब्रवीत् प्रियमाख्यामि ते देव शोकम् त्यज सुदारुणम् अस्मिन्मुहूर्ते भ्रात्रा त्वम् रामेण सह सङ्गतः निहत्य रावणम् रामः प्रतिलभ्य च मैथिलीम् उपयाति समृद्धार्थः सह मित्रैर्महाबलैः लक्ष्मणश्च महातेजा वैदेही च यशस्विनी सीता समग्रा रामेण महेन्द्रेण शची यथा एवमुक्तो हनुमता भरतः कैकयीसुतः पपात सहसा हृष्टो हर्षान्मोहमुपागमत् ततो मुहूर्तादुत्थाय प्रत्याश्वस्य च राघवः हनूमन्तमुवाचेदम् भरतः प्रियवादिनम् अशोकजैः प्रीतिमयैः कपिमालिङ्ग्यसम्भ्रमात् शिशे च भरतः श्रीमान् विपुलैरश्रुबिन्दुभिः देवो वा मानुषो वा त्वमनुक्रोशादिहागतः प्रियाख्यानस्य ते सौम्य ददामि ब्रुवतः प्रियम् गवाम् 100 च ग्रामाणाम् च 100 परम् सकुण्डलाः शुभाचारा भार्याः कन्यास्तु 16 हेमवर्णाः सुनासोरुः शशिसौम्याननाः स्त्रियः सर्वाभरणसम्पन्नाः सम्पन्नाः कुलजातिभिः निशम्य रामागमनम् नृपात्मजः कपिप्रवीरस्य तदाद्भुतोपमम् प्रहर्षितो रामदिदृक्षया भवत् पुनश्च हर्षादिदमब्रवीद्वचः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 25अधिकशततमः सर्गः।